कुम्भकारजीवनम्। कुम्भकारः कुटीरे वसति। कुटीरे in a hut. कुम्भकारः कुटीरे वसति। सः मृत्तिकया घटान् निर्माति। निर्माति makes. सः मृत्तिकया घटान् निर्माति। सः प्रातः काले नदीतीरं गच्छति। नदीतीरं बैंक ऑफ अ रिवर। सः प्रातः काले नदीतीरं गच्छति। सः नदीतः मृत्तिकाम् आनयति। मृत्तिका क्ले। सः नदीतः मृत्तिकाम् आनयति। सः मृत्तिकां भूमौ स्थापयति। स्थापयति टु कीप। सः मृत्तिकां भूमौ स्थापयति। सः मृत्तिकां हस्ताभ्यां मर्दयति। मर्दयति टु नीड द क्ले। सः मृत्तिकां हस्ताभ्यां मर्दयति। सः जलं च योजयति। योजयति टु add. सः जलं च योजयति। ततः मृत्तिका मृदु भवति। मृदु सॉफ्ट। ततः मृत्तिका मृदु भवति। कुम्भकारः चक्रस्य समीपे उपविशति। समीपे नियर बै। कुम्भकारः चक्रस्य समीपे उपविशति। सः चक्रं भ्रमयति। भ्रमयति टु रोटेट। सः चक्रं भ्रमयति। कश्चित् कुम्भः लघुः भवति। लघुः स्माल् इन् सैज़्। कश्चित् कुम्भः लघुः भवति। कश्चित् कुम्भः दीर्घः भवति। दीर्घः लाङ्ग् इन् सैज़्। कश्चित् कुम्भः दीर्घः भवति। कश्चित् कुम्भः विस्तीर्णः भवति। विस्तीर्णः स्पेशियस्। कश्चित् कुम्भः विस्तीर्णः भवति। एते कुम्भाः पाकशालायै सन्ति। पाकशाला किचन्। एते कुम्भाः पाकशालायै सन्ति। ततः सः नवानि पात्राणि छायायां स्थापयति। छायायाम् इन् द शेड्। ततः सः नवानि पात्राणि छायायां स्थापयति। पात्राणि शनैः शुष्कानि भवन्ति। शुष्कानि टु ड्रै अप्। पात्राणि शनैः शुष्कानि भवन्ति। तत्र भट्टी अस्ति। भट्टी किल्न्। तत्र भट्टी अस्ति। भट्ट्याम् अग्निः ज्वलति। ज्वलति टु बर्न्। भट्ट्याम् अग्निः ज्वलति। अग्निना पात्राणि दृढानि भवन्ति। दृढानि वेरि स्ट्राङ्ग्। अग्निना पात्राणि दृढानि भवन्ति। शुभानि पात्राणि पृथक् स्थापयति। पृथक् सेपरेट्लि। शुभानि पात्राणि पृथक् स्थापयति। ततः सः पात्राणि विपणीं नयति। विपणीं मार्केट्। ततः सः पात्राणि विपणीं नयति। विपण्यां जनाः घटान् क्रीणन्ति। क्रीणन्ति टु पर्चेस्। विपण्यां जनाः कुम्भान् क्रीडन्ति। स्वपरिश्रमेण
सः सन्तुष्टः भवति सन्तुष्टः happy and contented स्वपरिश्रमेण सः सन्तुष्टः भवति